पुंसी यो अस्वभाय दुद्वारं सदस्तां विचक्रमाणस्त्रे धोरुगायः प्रदद विष्णुस्तव देवी येन मृगो न भीमः कूजनो गिरिष्ठाः यस्योर्षत्रिषु विक्रमाणेष्वधिक्षयन्ति भुवनानि विषवा प्रविष्णवेशूषमे त्वमन्मागिरीक्षित उरुगायाय वृष्णे यदन्दीर्घं प्रयातौ सधस्थमेको विममे त्रिभिरित्पदेभिः यस्य त्रिपूर्णा मधुना पदान्यक्षीयमाणा स्वधया पदान्ती यौत्रिधातु पृथिवीमुतद्यामेको दाधारभुवनानि विषवा तदस्य प्रियमभिबाधो अश्यान्तरो यतरो देवयवो मदान्ति गुरुक्रमस्य स हि बन्धोरित्था विषणो परे पौरमे अथवा उत्साह यत्र गावो भूयिषङ्गायासाः अतराहतदुर्गायस्य वृष्णः परमं मदमवपादिभूरि प्रवः पान्तमन्धसो धियायते महेशूरा य विष्णवे चार्षता चासानूय पर्वतानामदाभ्यामहस्तस्थतुरर्वदेव साधुना एषमित्था समराणौ शमीवतोरिन्द्रा विष्णु सुतपावा मरुष्यति यामनज्याय प्रतिधीयमानमिकृशानोरस्तोरसनामोरुष्यथाः तायीं वरधन्यमैषस्य पौस्यन्यमातरामेदिरे दोषे भुजे कदाधिपतरो वरम्बरां वितरनामधृतीयमधिरोचने दिवः तत्तदिरस्य पौस्यां गृणीमशीलस्य तरातुरमृगस्य मीभुषाः ृगामनिर्दुग्रमिष्टोरुगायाय जीवसे निवेदस्य क्रमणे स्वरदृशो भिक्षाय मनजो भुरण्यति तृतीयामस्य न गिरादधर्षति वयश्च न पदयं गहपतत्रिणाः चतुरभिः सागन्नावदिन्दनामभिष्टक्रन्नवृत्तावीरवीकृतभिरीरोमिमानकुवाभिर्युवाकुमारः प्रत्येत्याह वाजरोदशेभ्यो भृतासो जयविभूतद्युम्न एव या ऊहप्रथाः अधादये विष्णो विदुषाशिदभ्यस्तोमो यज्ञश्चराद्यो हविष्माता यः पूर्याय वेधसे न वीयसे सुमज्जानये विष्णो वेददाशिनी यो जातमस्य महतो महे प्रवत्से दुश्रवोभिर्युज्यभ्य समस्तोदारः पूर्यथाविदर्तनान्दो नाम चिद्विवक्तनमहस्ते विष्णो सुमतिं भजामहे तमस्य राजा वरुणस्तमश्विना कृतो सदनन्दमारुतस्य वेधसाः राधारदक्षमुत्तममोहरविदां रजन्द विष्णुसखीवा अपूर्णते
विष्णोरस्तवीयान्द्वेषांह्यस्य स्थवीरस्य नामा विजक्रमे पृथिवीमेष एतान् क्षेत्राय विष्णुर्वनोषेदशस्य ध्रुवासोऽस्य गीरयोजनाः सौरक्षतो सुजनीमा चकारा प्रदत्ते अद्य शीतिविष्टनामार्यशौ सामिव युनान् विद्वान् तन्वाग्णामि तव समतौ यान् क्षयन्तमस्य रजसः पराके किमित्ते विष्णो परिलक्ष्यं भूत्प्रयद्वक्षे शीतिविष्टो अस्मि मावरपो अस्मदपगूह एतद्यरन्यरूपः समिथे बभूधा षट्ते विष्णुवासाग्रोणोऽपि तन्मे विषस्वजपि विष्टहव्याम् वरधान् दत्त्वा सुष्ठुतयो गिरो मे यूयम् पात स्वस्तिभिः सदा नः भद्रो भद्रया सुजमानागात् स्वसारञ्जालो अभ्येत् पश्चात् सुप्रकेतैर्द्युभिरद्भिर्विदिष्ठन्द्विषद्भिर्वर्णैरभिरामस्तातो मारुतीर्विरस्तुभ्योऽनन्दे आरते विश्वाभुवनानि हरि ॐ वासो शीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवाक्षरणं परमं परं विश्वतः परमान्नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः
परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकुं समुद्रेन्दं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यतोमुखम् अदो निश्यामितस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महद सन्दलकं शिलाभिस्तुलं मत्याकोशसन्निभम् तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वः विश्वतो मुखः सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधश्रायैरश्मयस्तस्य सन्तापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखानीयोर्ध्वाभ्यवस्थितः नीलतो यतमध्यस्थात् विद्युल्लेके वभास्वरा नीवारशोकवत्तन्वीपीताभास्वत्यनुपमा तस्याशिखाया मध्ये व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमः स्वराट् सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वमेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय आता कृष्ण यजुर्वेदातील तैत्तिरीय शाखेतील नारायण सूक्त म्हणले श्री गुरुभ्यो नमः हरी ओम। वेदामध्ये सामगायन भगवंताला अतिशय प्रिय असणारं आता या ठिकाणी सामगायन होणार आहे। सामवेदामध्ये जैमिनीय शाखा ह्या शाखेचं आता इथं सामगायन होत आहे। सर्वांनी श्रवण करावं। श्री गुरुभ्यो नमः हरिः ओम। वेदः करतदेयस्य गाणरूपेण वर्तते तेन ब्रह्मविदप्राहुः तल्वकारेति नामकः स्वीयपाणिः क्रियातन्त्रं धारणं नामलक्षणं साम्नाम्भोभ्य आत्माय विदधादिसभापतिः। ॐ औरुक्षये द्वे अदर्दरु समसृजो वीखाणि त्वामर्णावाण बल्बधानाम् आरा सृजाधारा
Ha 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 ha.
बन्धु प्रमुखमञ्जाय तदेवता गोप्रसन्ना वरदा भवतु सिद्धिरस्तु। आदित्यस्य रुजुरोदनं वाः आदित्यशो की जय की जय।